पार्वतीव धजे हर हर महादेव जय गणपतिविनायकं भजे गणपते वल्लीदेवसेनास्कान्धस्फुरणं सुब्रह्मण्य सुत्सभेश नमस्य भगां जय தென்னாட்டுடைய சிவனே போற்றி हृद्यास्महं जैर्नमसोपसत्या मित्रं देवं मित्रते जन्नोऽस्तु अनुराधान् हविषा वर्धयन्तः सर्वेषां देवी प्रसादेन दीर्घायुष्यमस्तु। Namaskaram. Welcome to Sahasrara Divine Rituals. Today we are going to perform the Sharada Purnima special Kamalatmika Devi Homam. We are going to start with Lord Ganesha Puja, then Puja Sankalpa, then Kalasa Puja, then Kamalatmika Moola Mantra Japa Parayana, and finally with Homam and Prarthana Sankalpa. Now our Guru will start with Lord Ganesha Puja. ओम महागणपतये नमः। हृद्यास्महं अनुराधान् हविषा वर्धयन्तः दीर्घायुष्यमस्तु। पवित्रपाणिः गुरुं प्रार्थ्य नित्यानन्दं पर्पसुखदं हेफलं ज्ञानमूर्तिं विश्वाधीतं गगनसदृशं तत्त्वमस्याधिलक्ष्यं एकं नित्यं विफलमचलं सर्वती साक्षिभूतं भावाधीतं द्रोणरहितं सद्गुरुं तं नमामि। गुरुचरणारविन्दाभ्यां नमः। अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। शुक्लां वरदं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ओं भूः तदेव लग्नं सुदिनं तदेवाधाराफलं विद्याफलं देवफलं तदैव लक्ष्मीपते ते वाणीपते ते गौरीपते सङ्कृतिकं स्मरामि करिष्यमाणस्य कर्मणः निर्विघ्नेन वर्षमाभ्यर्थमादौ विघ्नेश्वरपूजां करिष्ये अथो विघ्नेश्वरपूजां करिष्ये। तीर्थपात्रे गंगे च यमुने चैव गोदावरी सरस्वती जुम्भगाय विद्महे वासहस्ताय धीमहि वरुणाय सकलाराधनैश्वर्चितं दज्जलिः गणपतिं भूर्भुवस्सुवः सम्प्रोक्ष्य ॐ गणानाहं त्वा गणपतिं हवामहे कविं कवीनां ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोदविश्वेदसादरं तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि ॐ नमो व्राधपतये नमः प्रमदपतये एकदन्ताय शिवसुधाय ॐ श्रीं ह्रीं क्लीं ग्लौं गणपतये भूर्भुवस्सुरोमस्मिन् बिम्बे श्रीसिद्धलक्ष्मीवल्लभासमितमहागणपतिं ध्यायामि। ओम महागणपतये नमः। ओम गं गणपतये नमः। ओम गं गणपतये नमः। ओम गं गणपतये नमः। ओम गं गणपतये नमः। शुद्धोदक स्नानं समर्पयामि। स्नानानन्तरमाचमनीयं समर्पयामि। ओम गं गणपतये नमः। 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 ओम सुमुखाय नमः। ओम कपिलाय नमः। लंबोदराय नमः। विघ्नराजाय नमः। धूमकेतवे नमः। बालचन्द्राय नमः। वक्रतुण्डाय नमः। हेरम्भाय नमः। सिद्धिविनायकस्वामिने नमो नमः। नानाविधपरिमलपत्रपुष्पाणि दूर्वायुग्मार्चनं समर्पयामि। धूपदीपनिवेद्यातीराराध्य ॐ अघोरेभ्यो दघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः। दशाङ्कं कुङ्कुलं धूपं सुगन्धं सुगमनोहरम् महागणपतये नमः। धूपानन्तरमाचमनीयं समर्पयामि। गृहाणमङ्गलं दीपं त्रैलोक्यनिमिरापहम् भूर्भुवस्सुवः
फलस्यास्य प्रदानेन सफलाश्च मनोरथाः महागणपतये नमः इदम् अमृतोपहारं प्रथमात्मने नमः अनन्तरमाचमनीयं समर्पयामि कोटीवरसमायुक्तं कर्पूरताम्बूलं निवेदयामि समस्तोपचारान् समर्पयामि ॐ नमो गणपतये इदं सन्मङ्गलप्राप्त्यर्थं सर्वापराधक्षमापणार्थम् आनन्दकर्पूरनीराजनं सन्दर्शयामि दिव्यरक्षां धारयामि Please take the Ganapati Puja Karpura Arati. योपां पुष्पं वेद चन्द्रमा वा अपां पुष्पं ये एवं वेद आयतनवान् भवति मुक्ताकेसरसंयुक्तं स्वर्णपुष्पं ददाम्यहं वेदोक्तमन्त्रपुष्पाञ्जलिं स्वर्णपुष्पाञ्जलिं समर्पयामि गणपतिं प्रार्थ्य ॐ वज्रपाणिवन्दितं शूलपाणिनर्धरं वज्रपाणिवन्दितं शूलपाणिनर्धरं दण्डपाणिपूर्वजं दन्तपाणिमाश्रजे दण्डपाणिपूर्वजं दन्तपाणिमाश्रजे अपाम्पतिवर्षितं वाजुपधिविजितं पशुपति हास्यकं गणपति नाट्यकं आगुभागडं आशपूरकं विघ्ननायकं चिन्तयाम्यहं जय विघ्ननायकं चिन्तयाम्यहं सिद्धिगणपते जय बुद्धिगणपते सिद्धिगणपते जय बुद्धिगणपते वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा सर्वकार्येषु सर्वदा ஐந்து கரத்தினை யாரை முகத்தினை இந்தின் இளம்பிரை போலும் ஜெயற்றடை நந்தீவகந்தரை யாரக்குழுந்தினை புந்தியில் வைத்து அடிபோற்றுகின்றோமே மகாகணபதயே நமோ நமः ஆனந்த கோடி மனசாபீட்ட பிரார்த்தன பிரதக்ஷ நமஸ்கார புஷ்பாஞ்சலிம் சமர்ப்பயாமி புனரக்ஷதாநாதாய குட்டணம் கிருத்வா விக்லாம்பரதரம் விஷ்ணும் भात समस्त दुर्दक्षयद्वारा श्री परमेश्वर प्रीत्यर्थं शुभाभ्यां शुभे दिने शोभने मुहूर्त्याद्य ब्रह्मणः वैवस्वतमन्वन्तरेष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे शकाब्दे अस्मिन्नर्थवाणे व्यवहारिके संवत्सराणां मध्ये विश्वावसनाम संवत्सरे दक्षिणाधरे वर्षऋतौ कन्यामासे शुक्लपक्षे मङ्गलपौर्णमास्यां शुभतिथौ वासरः वासरस्तोऽद्य उत्तरपुरट्टपदा नक्षत्र संयुक्तायां शुभयोग शुभकर्ण एवं गुणसद्गुणशकर विशेषेण सट्टायाम् अस्यां वर्तमानायां पौर्णमास्यां शुभतिथौ मम भात समस्त ऋतुक्षद्वारा श्री परमेश्वर प्रीत्यर्थं Now we are going to perform the Puja Sankalpa of our devotees. Shivram and family. Kashyapa Gotram, Chitra Nachatram, Tulam Rasi, Shivram. अस्य यजमानस्य सह कुटुम्बस्य अभरणी नक्षत्रे मेषरासो जातं लोकेश नामधेयं सदभष नक्षत्रे कुम्भरासो जातं सुजन नामधेयं जन्म नक्षत्रे जन्मरासो जातं नाम नक्षत्रे नामरासो जातं सहस्रारा डिवेन् रिचुवल्स् राम्नालङ्कृतम् अस्य यजमानस्य यज्ञशालायां सर्वेषां क्षेमस्थैर्य धैर्य शौर्य वीर्य भज भाग्य आजुः आरोग्य आनन्द ऐश्वर्याणाम् अभिवृद्ध्यर्थं रोगदृढगात्रता शुद्ध्यर्थम् अस्मिन् आलयस्य विराजमान सिद्धलक्ष्मी वल्लभा समेत महागणपतेः परिपूर्ण प्रसाद सिद्ध्यर्थं श्री विद्या वाञ्छाकल्पलता महागणपतेः परिपूर्ण प्रसाद सिद्ध्यर्थं श्री वल्ली देवसेना समेत शिवसुब्रह्मण्य स्वामिनः परिपूर्ण कृपा कटाक्षुद्धर्थं श्रीमद्बालात्रिपुरसुन्दर्यम्बिका परिपूर्ण कृपा कटाक्षुद्धर्थं अंगोपांग प्रत्यंग देवता सहित महावाराख्यम्बिका परिपूर्ण कृपा कटाक्षुद्धर्थं क्षेत्रवाल भटकनाथ भैरव स्वामिनः प्रसाद सिद्ध्यर्थं आदित्यादि नवग्रह देवताः परिपूर्ण प्रसाद सिद्ध्यर्थं नंदिकेश्वर स्वामिनः परिपूर्ण कृपा कटाक्षुद्धर्थं सांब परमेश्वर सकचर
श्रीविद्या ललिता महात्रिभुवनसुंदरी भुवनेश्वरी राजराजेश्वरी परा भट्टारिका परिपूर्ण कृपाकटाक्ष दत्तम श्री नारायण सहचर कमलात्मिका महालक्ष्मींबिका परिपूर्ण कृपाकटाक्ष दत्तम कृपाकटाक्ष प्रसादेन च सर्वेषाम् इतः पूर्वं क्रियमाणानाम् इदानीं करिष्यमाणानां परं करिष्यमाणानां समस्तकार्येषु निर्विघ्नता सिद्ध्यर्थं समस्तकार्येषु मध्ये सम्भावित विघ्नचेतनपूर्वकं कार्येषु सर्वत्र सर्वदा सर्वतानुकूलवरप्रसाद सिद्ध्यर्थं सर्वेषां भक्तमहाजराणां सहकुटुम्बानां धर्मार्थकाम्यमोक्षदुर्वितफलपुरुषार्थसिद्ध्यर्थम् अष्टकाम्यार्थप्राप्त्यर्थं मनसि सङ्कल्प्य समस्तप्रार्थनाः पूर्णफलितप्राप्तिसिद्ध्यर्थं सर्वेषां भक्तमहाजराणां मनस्सञ्चलनिवारणार्थं मनक्लेशनिवारणार्थं मनस्सोगनिवारणार्थं मनश्चिन्तानिवारणार्थं मनस्सङ्कटनिवारणार्थं क्षणे क्षणे मनसा सन्तोषकरप्राप्त्यर्थं जातकरीतीनां जन्मलग्नात् चन्द्रलग्नात् द्वादश षष्ठाष्टमस्थानेषु सुतग्रहाणां निरीक्षितग्रहाणां पापग्रहसंयोगादि समस्तग्रहदोषाणां गृहोपद्रवाणां यदक्षणेन निवारणफलसिद्ध्यर्थं समस्त जन्मनक्षत्र जन्मराशिवशात् रामनक्षत्र रामराशिवशात् रक्तोपग्रहवशात् अङ्कग्रहवशात् उपग्रहवशात् गोचरग्रहवशात् षण्मासवशात् संवत्सरवशात् समस्त जातकरीतीनां आदित्यादि नवग्रहदेवतादोष निवारणार्थं समस्त अरिष्टशान्त्यर्थं सर्व अभीष्टताप्राप्तिसिद्ध्यर्थं सर्वेषां भक्तमहाजराणां जातकरीत्यानां दुष्टग्रह दुष्टस्थानाधिपत्य दुष्टग्रहोपद्रवाणां निवृत्तिद्वारा शुभ एकादशस्थानस्थितिफलवाप्तिसिद्ध्यर्थं समस्तरूपेण मङ्गलावाप्तिसिद्ध्यर्थं श्रीमते कमलाम्बिकादेवी परिपूर्णकृपाकटाक्षदत्तं श्रीकमलात्मिकादेवी परिपूर्णप्रसादेन च सर्वेषां भक्तमहाजनानां गृहेषु व्यापारस्थापनेषु च समस्त अप्राप्तलक्ष्मीनिवारणार्थं प्राप्तलक्ष्मीधर्ममार्गेण चिरकालसंरक्षणप्राप्तिसिद्ध्यर्थं समस्ते वास्तु शल्यशून्य अन्तरिक्षविघ्नदोषादीनां निवारणफलसिद्ध्यर्थं समस्तप्रतिबन्धकदोषाणां निवारणार्थम् अस्य सर्वेषां भक्तमहाजनस्य सुभिक्षभूमि सुभिक्ष गृहलाभप्राप्तिसिद्ध्यर्थं कमलात्मिकादेवी परिपूर्णप्रसादेन च सर्वेषां भक्तमहाजनानां कर्पकनिधि गच्छपनिधि शङ्कनिधि बत्पनिधि नन्तनिधि हेलनिधि मुकुन्दनिधि वरनिधि महाबत्पनिधि देरुनिधि चिन्तावणनिधि पारिजातनिधि मन्दारनिधि चन्तारनिधि हरिचन्द्रनिधि अमृतनिधि इत्यादि षोडशनिधि प्राप्तिपूर्वकं धनकनकवस्तुवाहन धेनु हिरण्य भुवनभोक्यखण्ड साम्राज्यविच्चन सन्तति चतुर्पराचक शतपीठ लक्ष्मीकटाक्षप्राप्त्यर्थं सर्वेषां कमलात्मिका परिपूर्णप्रसादेन च भविष्यत्काले सकलविध विघ्न दृष्टि शत्रु क्षुत्र मृत्यु संकट व्याधि उपद्रवाणां निवृत्तिपूर्वकं भविष्यत्काले सदा संतोषकर सकल सौभाग्यकर सकल संपत्कर सकल श्रेयस्कर प्राप्ति सिद्धिद्वारा सर्वेषां भक्तमहाजनस्य समस्त प्रार्थनाः पूर्णफलितप्राप्ति सिद्धिद्वारा अस्मिन् दिने कन्यामास पौर्णमास्यां सागन्तनीय श्री कमलात्मिका देवी परिपूर्णप्रसाद सिद्धिद्वारा श्री कमलात्मिका महाविद्या यथाशक्ति ध्यान आवाहनादि षोडशोपचार पूजा पुरस्सरे मूलमंत्र जपपारायण मूलमंत्र हवनाख्यम कर्म करिष्ये तदंगम आत्मस्थल पूजोपकरण सर्वत्र उपकरण शुद्ध्यर्थ शुद्धि पुण्याः वाचारं सद्य करिष्ये अक्षतानुत्रतो निरस्याधेन परमेश्वरं प्रीण जानी अपवुपस्पृश्य ओम गणानाहं त्वा गणपतिहं महागणपतये नमः समस्तोपचारान् समर्पयामि अस्मात् बिम्बात् महागणपतिमिदासुखमिदास्थानं प्रतिष्ठापयामि क्षेमाय पुनरागमनाय च ओम क्षत्रस्य राजा वरुणोऽधिराजः नक्षत्राणाकुं सदवृषक्वसिष्ठः तौ देवेभ्यः कृणुतो दीर्घामायुः महागणपति प्रसाद फलसिद्धिरस्तु। Please take the Ganapati Puja Prasada. ब्रह्मांड बिबीलिकान्तदिनवृच्छुजृम्भवाडास्फुटं जाग्रत् स्वप्न सुषुप्तिभासगतजा सर्वत्र जातिं यति सा देवी जगदम्बिका भगवती श्रीराजराजेश्वरी श्रीविद्या गरुडानिधि शुभकरी भूजात् सदा श्रेयसे श्रीललिता महात्रिपुरसुंदरी भुवनेश्वरी राजराजेश्वरी परा भट्टारिकां भाजी नमो नमः।
ओम अध बम भैरवा बम भद्रकालीर्वा बम भैरवादिर्वालं लंबोदरा नमः अस्य श्री आश्रमास्तीर्य सौः इति द्वादशवारम् अभिमन्त्रजा ओम अस्य श्री पृथिव्या मेरुपृष्ठे सुतरं चन्दः कूर्मो देवता आसने विनियोगः पृथ्वी त्वया धृता लोका देवी त्वमुष्णा धृता त्वं सदारयिमां देवी पवित्रं गुरुशासनं सरासनाय वीरासनाय योगासना अनन्तासनादिर्मः आधारशक्ति कमलासनादिर्मः दिशुकासने भविष्य ओम शंखं चन्द्रार्कदैवध्यं मध्ये वरुणदैवतं वृष्टे प्रजावस्तत्र त्वंपुरा सागरोत्पन्नां पूजितः सर्वदेवैश्च पाञ्चजन्यनमोऽस्तुते पाञ्चजन्यायुत्महे पवनराजाय धीमहि पाञ्चजन्यायुत्महे पवनराजाय धीमहि पाञ्चजन्यायुत्महे पवनराजाय धीमहि शङ्कराजन्ध्याजामि संगाजर्मः धवलाजर्मः पाञ्चजन्यार्मः पर्जन्यार्मः आकाशमण्डलाताकृष्य सर्वतीर्थगणदेवताभ्यो नमः समस्तोपचारान् समर्पयामि तत्सङ्गे इमं मे वरुणाश्रीदेहमुद्याचमटजामि अहेडमानवर्णेह बोद्युरुषकं सवानाजिप्रमूषीः अस्मिन् सङ्गे सकलतीर्थाधिपतिं श्रीवरुणं ध्यायामि वरुणस्यैतमासनं वरुणाय नमः वरुणाय नमः वरुणाय नमः वरुणाय नमः स्नानानन्तरमाचमनीयं समर्पयामि वरुणाय नमः गन्धस्योपरिहरिद्रा कुङ्कुमं समर्पयामि वरुणाय नमः पुष्पैः सम्पूजयामि प्रसेदसे नमः अपाम्पतके नमः तीर्थराजाय नमः वर्जन्याय नमः ओषधीनां पतये नमः वायुर्नृत्यमध्यस्थाय नमः अनर्घमणिभूषणाय नमः श्वेतच्छत्राय नमः ओम विराट्पदगे वरुणमूर्तये नमो नमः नानाविधपरिमलपत्रपुष्पाञ्जलिं समर्पयामि दशद्रव्यसमायुक्तं वरुणाय नमः दोमाग्रापयामि धूपानन्तरमाचमनीयं समर्पयामि साध्यं द्रवत्संयुक्तं गृहाणमङ्गलं देवं त्रैलोक्यतिमिरापहं दीपानन्तरं भूर्भुवस्सुवः बलस्यास्य प्रदानेन सफलास्य मनोरथाः अनन्तरमाचमनीयं समर्पयामि कोकीफलसमायुक्तं कर्पूरचूर्णसंयुक्तं वरुणाय नमः कर्पूरताम्बूलं निवेदयामि तन्नो वरुणप्रचोदयात् अनन्तरमाचमनीयं समर्पयामि वर्जन्योपापामायतरं यः पर्जन्यस्यायतरं वेद आपो वै पर्जन्यस्यायतरं वरुणाय नमः मन्त्रपुष्पाञ्जलिं समर्पयामि वरुणं प्रार्थ्य मन्त्रहीरं क्रियाहीरं भक्तिहीरं जलाधिपा नमो नमस्ते स्फटिकप्रभाग सुश्वेतहाराय सुमङ्गलाय सुपासहस्ताय जशासनाय जलाधिनाथाय नमो नमस्ते प्रार्थना पुष्पाञ्जलिं समर्पयामि पुण्याशुकर्मणि सर्वेभ्यो ब्राह्मणेभ्यो नमः भवद्भिरनुज्ञातः पुण्यं पुण्याहं वाचयिष्ये ॐ आपः ॐ गन्ताः ॐ सुमनसः ॐ अक्षतम् ॐ अन्वाहारजः ॐ दक्षिणाः बहुधेयम् इडादे बहुर्वणुरिघ्निर्सुदृक्तावधान् सुहुक्तवाजपृथिविमा धर्मामाहिकुं सेर्वतमनिष्येवत जनिष्येवत वक्ष्यामि मधु वदिष्यामि मधुपतिं देवैभ्यो वाचमन्त्यासकुं श्रोषेण्यां व्यस्तं मा देवा अवन्तु शोभाजै पितरोडपतन्तो मनः समाधीयताम् प्रसीदन्तु भवन्तः शान्तिः पुष्टिः तुष्टिः वृद्धिः अविघ्नौ आयुष्यं आरोग्यं अचरमैश्वर्यं धनधान्यसमृद्धिः गोब्राह्मणेभ्यः शुभम् ऐशान्यां हृदयशरणशरम् आग्नेयां यत्पापं तत्पति हतम् उत्तरे कर्मण्यमविघ्नम् उत्तरोत्तराभिवृद्धिः सर्वासम्पदः सर्वशोभनं पुण्याः कालो वाच्यताम् तत्त्वत्कुर्वीतोपव्यूढं यदा वै सूर्यवतैधि यत्र नक्षत्रनिधि यत्र जगन्यम्बस्येधे पुण्याः एव कुरुते
ओम पुण्याहं स्वस्तिं भवन्तो भ्रवन्तो कर्मणे स्वस्तिः रिद्धिं भवन्तो भ्रवन्तो कर्मरध्यतामृतसमृद्धिः पुण्यासमृद्धिः शुभं कर्म श्री महादेवी प्रियतां भगवती कमलात्मिका दजः ओंकारं बिन्दु संयुक्तं नित्यं ध्यायन्ति योगिनः कापतं मोक्षतं चैव नवन्दर्षजो देवानन्ति अप्सरसाङ्करम् महादेवं महात्मानं महाध्यानपराजनं शिवं शान्तं जगन्नाथं लोकानुग्रहकारकं वाहनं ऋषभो यस्य वासुकी कण्ठभूषणं यत्र यत्र स्थिरो देवा सर्वव्यापि महेश्वर शिवाय देवदेवाय महादेवाय भाविने परमेशाय सिद्धाय सर्वसिद्धिप्रदायिने जुम्भकाय विद्महे वासहस्ताय धीमहि वरुणाजर्मः सकलाराधनैस्वर्चितं तत्त्वायामि ब्रह्मणा वन्दमानसदासास्तेजमानो हविर्भिः अस्मात् संगात् वरुणमिदासकमिदास्तामदट्टा भजामि पुण्याहजरेण सर्वत्राणि च प्रोक्ष्यस्थलं पवित्रीकृत्य अमीवः वास्तोष्पदे विश्वारूपाण्याविशन् शिवकं शिवं शुभाकं शुभम् अपवित्रपवित्रो वा सर्वावस्थाहं गतोऽपि वा यस्परेत्साम्भवीषाणं सबाह्याभ्यन्तरः शुचिः भूर्भुवस्सु भो भूर्भुवस्सु भो भूर्भुवस्सु वाः सर्वारिष्टशान्तिरस्तु। अद तीर्थपात्रे अग्निमण्डलाय नमः आदित्यमण्डलाय नमः सोममण्डलाय नमः ओम जुम्भकाय विद्महे वासहस्ताय धीमहि तन्नो वरुणः प्रचोदयात् स्वदा देव्यै च विद्महे सर्वसिद्ध्यै च धीमहि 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 अस्त्रकवचाभ्यः रक्षाकुण्डले विधाय दज्जलैः पूजोपकरणानि च प्रोक्ष्य पूजामण्डपं च प्रोक्ष्य स्वात्मानं प्रोक्ष्य सर्वं देवीमयं भावयेत्। एकण्ठे सुस्वरे पीठे कण्ठात्मनिभूषिते वादयन्ति पराडन्ते कण्ठादेवीं प्रपूजये सर्ववाद्योत्तमे कण्ठे देवी पूजनकालोऽयं त्वां तु सम्पूजयामि यहं कण्ठोपरिस्थितवृषभे वृषभस्थशिरोन्तदेशे रुद्राज नमः गलान्तदेशे विष्णवे नमः जान्वन्तदेशे ब्रह्मणे नमः दण्डे शिवाज नमः नाले ब्रह्मेन्द्रदेवताभ्यो नमः ओष्ठे वायुदेवाज नमः जिह्वायां सरस्वती नमः सुशिरे सोमदेवाज नमः कण्ठादेवताभ्यो नमः समस्तोपचारान् समर्पयामि आगमार्तं तु देवानां गुरुगन्धारवं तत्र देवताह्वानलाञ्छनम् इति घण्टां सन्धाट्य दीपदेवी महादेवी शुभं भवतु मे सदा दीपदेवी जै नमः सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते दीपमहालक्ष्मी नमः प्रार्थनापूर्वक नमस्कारान् समर्पयामि। ओम देहो देवारज प्रोक्तो जीवो देवसनातनः त्यजेज्ञानमाल्यं सोऽहं भावेन पूजयेत् आत्मा मे शुद्ध्यन्तां ज्योतिरहं विरजा विभात्मा पूजासुग् स्वाहा अंतरात्मा मे शुद्ध्यन्तां ज्योतिरहं विरजा विभात्मा पूजासुग् स्वाहा परमात्मा मे शुद्ध्यन्तां ज्योतिरहं विरजा विभात्मा पूजासुग् स्वाहा हंस हंसाज विद्महे परमहंसाज धीमहि तन्नो हंस प्रचोदयात् हंस हंसाज विद्महे परमहंसाज धीमहि तन्नो हंस प्रचोदयात् हंस हंसाज विद्महे परमहंसाज धीमहि आमात्परेर्वा मन्दरात्परेर्वा परमात्परेर्वा ह्रीं ज्ञानात्परेर्वात्मदेवताभ्यो नमः समस्तोपचारान् समर्पयामि। ओम शिवाचार्यपर्यन्तां शङ्कराचार्यमध्यमां गुरुचरणारविन्दाभ्यां नमः। ओम सामान्यर्गजरणा वेदिकां प्रोक्ष्य ओम अधेम अग्निधूतं वृणीमहे होदारं विश्ववेदसमस्य यज्ञस्य सुकृतं राम ह्रीं रूं रैं रौं रः रमरवरजुम् अग्निमण्डलादिर्मः धूम्रार्षि सकलादिभ्यो नमः। ओम आसत्येन सावर्धमानोन् वेशगणवृतं मर्त्यञ्च ओम हां ह्रीं हूं हैं हौं हः हमलवरजुम् आदित्यमण्डलादिर्मः तपिन्याद्वासकरादिभ्यो नमः आभ्याजस्व समेत देवस्वमूर्तिजम् ओम सां सीं सूं सैं सौंसः समलवरजुं सोमण्डलाज नमः अमृतादिषोडशकलादिभ्यो नमः
तन्मध्ये कलशस्य मुखे विष्णुकण्ठे रुद्रसमाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणाः स्तुताः ऋग्वेदोऽथ यजुर्वेदो सामवेदोऽप्यदर्पणः अङ्गैः च सहिता सर्वे कलशाम्बुसमाश्रिताः गङ्गे च यमुने चैव गोदावरी सरस्वती ऊर्ध्वाक्रे राक्षसान् घोरान् सिन्धिकर्मविकादिनः वृक्षा समुद्भूता सागाजां पल्लवत्वचः युष्मान् कुम्भैर्पजामि नारिकेळ समुद्भूता त्रिनेत्रहरसंवता सर्वे समुद्रास्तरिततीर्थान् सनुता हर्ताः ओम श्रीं ह्रीं क्लीं महाबन्धूकाजर्मः कालाग्निरुद्राजर्मः मूलप्रकृतिर्मः आधारशक्तिर्मः आदिकूर्माजर्मः अनन्ताजर्मः वराहाजर्मः ओम अमृतार्णवाजर्मः क्षीरसमुद्राजर्मः रत्नद्वीपाजर्मः हेवकरतेर्मः अनन्तरोध्याराजर्मः मणिपूतलाजर्मः रत्नमण्डपाजर्मः ओम स्वर्णवेदिकाजीर्मः नवरत्नमय सिंहासनाजर्मः धर्माजर्मः ज्ञानाजर्मः वैराग्याजर्मः ईश्वरजाजर्मः अधर्माजर्मः अज्ञानाजर्मः वैराग्याजर्मः नैश्वर्याजर्मः सत्त्वाजर्मः रहस्येर्मः तमसेर्मः माजाजीर्मः विद्याजीर्मः अनन्ताजर्मः पत्वाजर्मः अनन्तगन्धाजर्मः संभिन्नालाजर्मः प्रकृतिमज भद्रेभ्योर्मः विकृतिमज केसरेभ्योर्मः पञ्चाशत्वर्णकर्णिकाजीर्मः अमर्घमण्डलाजर्मः सूर्यमण्डलाजर्मः मम सोमण्डलाजर्मः आमात्मनेर्मः अम्मन्तरात्मनेर्मः परमात्मनेर्मः ह्रीं ज्ञानात्मनेर्मः ओम ज्ञानदत्वात्मनेर्मः माजादत्वात्मनेर्मः विद्यादत्वात्मनेर्मः करादत्वात्मनेर्मः वरदत्वात्मनेर्मः ओम श्री महालक्ष्मी कमलात्मिका संयोग योगपद्मपीठासनाजनमः ओम पूर्वादि ब्राह्मजीर्मः माहेश्वरनीलगौमारजीर्मः विष्णुजीर्मः चामुण्डाजीर्मः शिवदुर्गायै नमः तन्मध्ये देवीं ध्याजेत् ओम यासा भत्मासनस्था विपुलघटितटी भद्मभद्राजदाक्षी गम्भीरा वर्धना विस्तनवर्णमिता शुभ्रवस्त्रोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणगचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम सुदुग्रहे सर्वमाङ्गल्ययुक्ता श्रीकमलात्मिका वरदचैतन्यमूर्तिं कल्पयामि नमः ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्वजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेतो महावाह महादेव्यै च विद्महे विष्णुपत्नी च धीमहि ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः महावत्वानान्तस्ते कारणानन्दविग्रहे सर्वभूतहिते मातः ये ह्येहि परमेश्वरी ये ह्येहि देवदेवेशी त्रिपुरदेवपूजिते परामृतप्रिये शीघ्रं सान्निध्यं कुरुशुद्ध्यते देवेशि भक्तसुलभे सर्वावृतसंविते यावत्त्वां सुखिष्यामि तावत्त्वं सुस्थिरा भव अस्मिन् कुम्भे श्रीकमलात्मिका देवीं ध्यायामि आवाहयामि अस्य श्री प्राणप्रतिष्ठामहामन्त्रस्य ब्रह्म विष्णु महेश्वरारजहारके सामद्रबाणसिन्धांसि सकल जगत सृष्टि स्थिति संहार कारणे प्राणशक्तिपरा देवता आम बीजम ह्रीं शक्ति क्रोम कीलकम प्राणप्रतिष्ठार्थे जपे विनियोगः आमंगुष्ठाभ्यां नमः ह्रीं तर्जनीभ्यां नमः क्रोमध्यमाभ्यां नमः आमनामिकाभ्यां नमः ह्रीं करणटिकाभ्यां नमः क्रोम करधलकरपृष्ठाभ्यां नमः आम हृदयाजर्मः ह्रीं शिरसे स्वाहा क्रोम शिखाजीविषडे आम कवचाज हुं ह्रीं नेत्रत्रयाज औषधे क्रोमस्त्राजभूर्भुवस्वरोमि दिग्बन्तः ध्यानम् रक्ताम्भोधिस्तबोधोल्लसधरुणसरोजातिरुटाकराब्जैः वासं कोदण्डमिक्षूद्भवनिगुणव्यङ्कुशं पञ्चपाडाड् बिभ्राणासुरकपालादृणलसिता वीणवक्षोरुहाट्या देवी बालार्घवर्णा प्राणशक्तिपरा नः आं ह्रीं क्रों ह्रीं आं यरलवशसहों हंसः सोऽहं सोऽहं हंसः आं यां रां लं वं शं शं सं हं लं क्षम् अस्मिन् कुम्भे श्रीकमलात्मिका प्राणाह्य प्राणाः मूर्तौ जः स्थितः सर्वेन्द्रियाणि वाङ्मनः त्वक्चक्षुश्रोत्रजिह्वाघ्राणवाक्पाणिपाद प्राणो भानुं यानो दानसमानाः यैवागत्य स्वस्ति सुखं चरन् दट्टन् स्वाहा सान्निध्यं कुरु कुरु स्वाहा आवाहितो भव ओम भूः प्राणामदट्टा भजामि ओम सुवः प्राणामदट्टा भजामि भूर्भुवः सुवः जीवन्प्रतिष्ठा भजामि प्राणप्रतिष्ठापनकाले प्राणशक्ति नमः
ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूध्यै नमः पुनरावाहयामि। ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूध्यै नमः रत्नसिंहासनार्थम् अक्षतान् समर्पयामि। ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूध्यै नमः। ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूध्यै नमः हस्तयोः अर्घ्यं समर्पयामि। ह्रीं क्लीं ऐं सौः जगत्प्रसूध्यै नमः मुखे आचमनीयं समर्पयामि। ऐं सौः जगत्प्रसूध्यै नमः मधुपर्गं समर्पयामि। ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूध्यै नमः शुद्धोदकस्नानं समर्पयामि। स्नानानन्तरम् आचमनीयं समर्पयामि। ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूध्यै नमः सकञ्चुकवस्त्रं समर्पयामि। ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूध्यै नमः प्रथमभूषणमाङ्गल्यसूत्रं समर्पयामि। श्रीं ह्रीं क्लीं ऐं सौः नानाविधाभरणानि समर्पयामि। ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूध्यै नमः दिव्यपरिमलगन्धान् धारयामि। जगत्प्रसूध्यै नमः गन्धस्योपरि अलङ्करणार्थं हरिद्रा कुङ्कुमं समर्पयामि। जगत्प्रसूध्यै नमः मङ्गलाक्षतान् समर्पयामि। जगत्प्रसूध्यै नमः पुष्पैः सम्पूजयामि। ओम प्रकृत्यै नमः। ओम विद्यायै नमः। ओम सर्वभूतहितप्रदायै नमः। ओम श्रद्धायै नमः। ओम विबोध्यै नमः। ओम सुरभ्यै नमः। ओम परमात्मिकायै नमः। ओम वाचे नमः। ओम पद्मारजायै नमः। ओम पद्मायै नमः। ओम शुचये नमः। ओम स्वाहायै नमः। ओम स्वधायै नमः। ओम सुधायै नमः। ओम धन्यायै नमः। ओम हिरण्मय्यै नमः। ओम लक्ष्मी नमः। ओम नित्यपुष्टायै नमः। ओम विभावर्यै नमः। ओम अदित्यै नमः। ओम दिद्यै नमः। ओम दीप्तायै नमः। ओम वसुधायै नमः। ओम वसुधारण्यै नमः। ओम कमलायै नमः। ओम कान्तायै नमः। ओम कामायै नमः। ओम क्षीरोदसम्भवायै नमः। ओम अनुग्रहप्रदायै नमः। ओम बुद्धये नमः। ओम अनगायै नमः। ओम हरिवल्लभायै नमः। ओम अशोकायै नमः। ओम अमृतायै नमः। ओम दीप्तायै नमः। ओम लोकशोकविनाशिन्यै नमः। ओम धर्मलयायै नमः। ओम करुणायै नमः। ओम लोकमात्रे नमः। ओम पद्मिन्यै नमः। ओम पद्मगन्धिन्यै नमः। ओम पद्मोद्भवायै नमः। ओम रमायै नमः। ओम पद्ममालाधरायै नमः। ओम पद्मोद्भवायै नमः। ओम पद्ममुख्यै नमः। ओम पद्ममालाधरायै नमः। ओम देव्यै नमः। ओम पद्मिन्यै नमः। ओम पद्मगन्धिन्यै नमः। ओम पुण्यगन्धायै नमः। ओम सुप्रसन्नायै नमः। ओम प्रसादाभिमुख्यै नमः। ओम प्रभायै नमः। ओम चन्द्रवदनायै नमः। ओम चन्द्रायै नमः। ओम चन्द्रसहोदर्यै नमः। ओम इन्दिरायै नमः। इन्दुशीतलायै नमः। ओम आह्लादजनन्यै नमः। ओम पुष्टियै नमः। ओम शिवायै नमः। शिवं भास्कर्यै नमः। बिल्वनलजायै नमः। वरारोहायै नमः। यशस्विन्यै नमः। वसुन्धरायै नमः। उदाराङ्कायै नमः। हरिण्यै नमः। हेममालिन्यै नमः। धनधान्यगर्यै नमः। सिद्धये नमः। स्त्रैणसौम्यायै नमः। शुभप्रदायै नमः। नृपवेश्मकथानन्दायै नमः। वरलक्ष्मी नमः। वसुप्रदायै नमः। शुभायै नमः। हिरण्यप्राकारायै नमः। समुद्रधनजायै नमः। जयायै नमः। मङ्गलायै नमः। देव्यै नमः। विष्णुवक्षस्थलस्थितायै नमः। विष्णुपत्नी नमः। प्रसन्नाक्षी नमः। नारायणसमाश्रितायै नमः। देव्यै नमः। सर्वोपद्रववारिण्यै नमः। नवदुर्गायै नमः। महाकाळ्यै नमः। ब्रह्म विष्णुशिवात्मिकायै नमः। नमामि कमलात्मिकायै नमः। भुवनेश्वरि महालक्ष्मी नमो नमः। नानाविधपरिमलपत्रपुष्पाणि समर्पयामि। आग्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूध्यै नमः। गृहाणमङ्गलं दीपं त्रैलोक्यतिमिरापहम्। जगत्प्रसूध्यै नमः। ज्ञानप्रदोय दीपं दर्शयामि। फलेन फलितं सर्वं त्रैलोक्यं च चराचरम्। ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूध्यै नमः। भूर्भुवस्सुवः भोगीवलसमायुक्तं कर्पूरचूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यताम्। अनन्तरमाचमनीयं समर्पयामि। समस्तोपचारान् समर्पयामि। यत् कर्पूरज्योतिः। ओम सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके
ఓం నమో దేవ్యై మహాదేవ్యై శివాజై సతతం నమః నమః ప్రకృత్యై భద్రాజై నిజతాం ప్రణతాస్మతాం మహాదేవ్యై చ విద్మహే విష్ణుపత్ని చ ధీమహి ఓం శ్రీం హ్రీం క్లీం ఐం సౌః జగత్ప్రసూద్యై నమః కమలాత్మికా దేవ్యై నమః కర్పూర నీరాజనం సందర్శయామి దివ్యరక్షాన్ ధారయామి Please take the Karpura Arati. యోపాం పుష్పం వేద చంద్రమా వాభాం పుష్పం యయేవం వేద ఆయతనవాన్ భవతి వేదోక్తం పుష్పాంజలిం సమర్పయామి దేవదేవ జగన్మాతే జగదానందకారిణి జపాధ్వర ప్రవర్తోహమనుజ్ఞాం దేహి మే శ్రీయే ఇది ప్రార్థ్య భవిష్యాజవం విధాయ ఓం హిరణ్యవర్ణాం హరిణీం సువర్ణరజతశ్రజాం చంద్రాం హిరణ్మయీం లక్ష్మీం తాం ఆవహజాతవేతో లక్ష్మీవరపగామినీం హిరణ్యం బంధే జంకామస్వం పురుషాణహం అశ్వపూర్వామృతమధ్యామస్తి నాద ప్రబోధినిం శిఖందేవీం బహ్వజే శ్రీర్మాదేవీర్జుషతాం వత్మే స్థితాం వత్పవర్ణాం తామిహోపక్వజే సృజం చంద్రాం ప్రభాసామ ససాజ్వలంతిం శిఖంలోకే తాం భద్మినీమీం చరణమహం ప్రబధ్యే లక్ష్మీర్మే నశ్యతాం త్వాం వృణే ఆదిత్యవర్ణే తపసోతి జాతో వనస్పతిస్తవ వృక్షోద బిల్వః ఉపైదు మాం దేవసఖకీర్తిశ్చవనినా సహ శుద్ధిపాసామలాన్ జ్యేష్ఠావలక్ష్మీర్నాసజాం యహం గంధద్వారాందురాదర్శాం నిత్యపుష్టాంగరీషిణీం మనసక్కావమాఘోదిం వాచः సత్యమసీమహి కర్ధమేన ప్రజాభూతా మయి సంభవకర్తమాం ఆభసృజంతు స్నిగ్ధాని శుక్లీతవసమే గృహే ఆర్ద్రాం పుష్కరిణీం పుష్టిం సువర్ణాం హేమమాలినీం ఆర్ద్రాం యక్కరిణీం యష్టిం పింగళాం పద్మమాలినీం తాం ఆవహ జాతవేతో లక్ష్మీవరపగామినీం మహాదేవ్యై చ విద్మహే విష్ణుపత్ని చ ధీమహి శ్రీర్వర్చస్వమాజుష్యమారోహోఘ్యమావీతా స్వభామానం మహీయతే ఓం ఓం శ్రీం హ్రీం క్లీం ఐం సౌః జగత్ప్రసూద్యై నమః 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 ఓం శ్రీం హ్రీం క్లీం ఐం సౌః జగత్ప్రసూద్యై నమః
ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः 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 ॐ श्रीं ह्रीं क्लीं ऐं सौः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः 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 ॐ श्रीं ह्रीं क्लीं ऐं सौः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः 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 ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः
ॐ श्रीं ह्रीं क्लीं जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः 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 ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः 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 ॐ श्रीं ह्रीं क्लीं ऐं सौः प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः
ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः
ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं ऐं सौः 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 ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं ऐं सौः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः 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 ओम श्रीं ह्रीं क्लीं ऐं सौः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः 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 ओम श्रीं ह्रीं क्लीं ऐं सौः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः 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 ओम श्रीं ह्रीं क्लीं ऐं सौः ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं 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 ऐं सौः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः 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 ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः
ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं ऐं सौः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः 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 ओम श्रीं ह्रीं क्लीं ऐं सौः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः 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 ओम श्रीं ह्रीं क्लीं ऐं सौः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः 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 ओम श्रीं ह्रीं क्लीं ऐं सौः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः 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 ओम श्रीं ह्रीं क्लीं ऐं सौः ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ओम श्रीं ह्रीं क्लीं ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः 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 ओम गुह्यादिगुह्यगोत्रीत्वं ग्रहाणास्पत्कृतं जपं सिद्धिर्भवतु मे देवी मयि स्थिरा श्रीकमलात्मिका देवी नमो नमः अनेन दिव्यमङ्गलजपेन भगवती सर्वात्मिका श्रीकमलात्मिका महाविद्याः प्रीयताम्
Now we are taking the short break. After the break, we will start the homam. Please stay with us.
स्थानगदेवतं सवोढवस्य वाहं सुरे विष्णोर्विष्णोर्विष्णोः ब्रह्मणे नमः धर्मराजाय नमः सोमाय नमः रुद्राय नमः विष्णवे नमः इंद्राय नमः श्वेताजी नमः पीताजी नमः अरुणाजी नमः ज्वरन्नी नमः ज्वारन्नी नमः कपिलाजी नवशक्तिभ्यो नमः तन्मध्ये वैश्वानर योगपीठमर्चयेत् तन्मध्ये अग्निं प्रज्वाल्य ॐ नराज विद्महे लालीलाय धीमहि तन्नो अग्नि प्रचोदयात् अग्निमिद्वाग्निं प्रज्वाल्य सप्तार्षं च बिभ्राणामक्षमालागमण्डलम् कुण्डमध्ये स्वाहा सदा समितिग्नेश्वरं ध्यायामि यज्ञेश्वरस्येदमासरं यज्ञेश्वराजर्महापादयोपाद्यं नस्तयोर्घ्यं के आचमनीयं भूर्भुवस्वः शुद्धोदकस्नानं शानानन्तरमाचमनीयं समर्पयामि वस्त्रघ्नोत्तरी आभरणगन्धपुष्पाक्षतैरलङ्कृत्य सर्वोपचारैः सम्पूज्य अग्नजेर्महाउदवहाधर्माउदासने नमः कृष्णपत्रेर्मः देवंकाय नमः सप्तदिक्पाय नमः वैश्वानराय नमः जातवेशे नमः स्वाहा सदा विघ्नेश्वराय नमः नानाविधपरिमलपत्रपुष्पाणि समर्पयामि स्वार्थमक्षतान् समर्पयामि विघ्नेश्वराय स्वाहा आज्योपहारं नवेदयामि अनन्तरमाचमनीयं समर्पयामि समस्तोपचारान् समर्पयामि ब्रह्मणे नमः विष्णवे नमः रुद्राय नमः योन्यां गौरजै नमः इंद्राय नमः अग्नजे नमः जमाय नमः नर्तके नमः वरुणाय नमः कुबेराय नमः ईशानाय नमः अग्नजे नमः आत्मने नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः ओम ओम वैश्वानराज विद्महे लालीलाय धीमहि तन्नो प्रचोदयात् स्वाहा वैश्वानराज विद्महे लालीलाय धीमहि वैश्वानराय विद्महे लालीलाय धीमहि मंत्रहीनं गिरिजाहीनं भक्तिहीनं हुदासना यत्पूजितं मया देवा परिपूर्णं तस्तुते इति प्रार्थ्य अग्निहृद्वत्मे भूर्भुवस्सुवः सम्प्रोक्ष्य ओम श्रीं ह्रीं क्लीं महामण्टोकाजर्महाकालाग्निरुद्राय नमः मूलप्रकृतिर्मादारशक्तिर्मादिगुर्माय नमः वराहाय नमः अनन्ताय नमः भूमजीर्मृदारणवाय नमः क्षीरसमुद्राय नमः रत्नद्वीपाय नमः हेमकरजैर्वनन्दरोध्याराय नमः मणिपूतलाय नमः रत्नमण्डपाय नमः स्वर्णवेदिकाजीर्वाणवरत्नसिंहासनाय नमः धर्माय नमः ज्ञानाय नमः वैराग्याय नमः ईश्वरजाय नमः धर्माय नमः ज्ञानाय नमः वैराग्याय नमः ईश्वरजाय नमः सत्वाय नमः रसे नमः तपसे नमः माजाजी नमः विद्याजी नमः अनन्ताय नमः उत्तमाय नमः आनन्दगन्धाय नमः संविन्नाराय नमः भद्रेभ्यो नमः कृतभद्रेभ्यो नमः पंचाशत्वर्णकर्णिकाजी नमः अम्बर्कमण्डलाय नमः ओम सूर्यमण्डलाय नमः ओम सोममण्डलाय नमः आमात्मने नमः मन्दरात्मने नमः ओम परमात्मने नमः ह्रीं ज्ञानात्मने नमः ज्ञानदत्वात्मने नमः विद्यादत्वात्मने नमः माजादत्वात्मने नमः कलादत्वात्मने नमः वरदत्वात्मने नमः तन्मध्ये ओम श्री कमलात्मिका संयोग योगपीठासनाय नमः ब्राह्मजीर्मा महेश्वरीर्म गोमारीर्मा विष्णुजीर्मा वाराहीर्मः शिवदुर्गायै नमः तन्मध्ये देवीं ध्यायेत् यासा भत्मासनस्था विवरघटितटी पद्मभद्राजदाक्षी गम्भीरावर्धनाभिस्तनभरणमिता शुभ्रवस्त्रोत्तरीया लक्ष्मीर्दिविजैर्गजेन्द्रैर्मणिगणखचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता वसुदिग्रहे सर्वमाङ्गल्ययुक्ता महालक्ष्मी अमृत चैतन्य मूर्तिं कल्पयामि नमः ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्वजां जातवेतो महावः महादेवी च विद्महे विष्णुपत्नी च धीमहि ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः अस्मिन् अग्नौ कमलात्मिकां ध्यायामि आवाहितो भव सन्निहितो भव सन्निर्धो भव सम्मुखी भव अवकुण्ठिता भव सुप्रीता सुप्रसन्ना वरदा भव प्रसीद प्रसीदधैर्यजोनिपद्मनम् ओं भुवः सुवः भूर्भुवः स्वः प्राणप्रतिष्ठा भजामि प्राणप्रतिष्ठापनकाले ताडिमी फलं निवेदयामि अग्निस्वरूप महालक्ष्मी नमो नमः आसनं कल्पयामि नमः स्वाहा पाद्यं कल्पयामि स्वाहा अर्घ्यं कल्पयामि नमः स्वाहा आचमनीयं कल्पयामि नमः स्वाहा शानं कल्पयामि नमः स्वाहा वस्त्रोत्तरीयं कल्पयामि स्वाहा उपवीताभरणं कल्पयामि स्वाहा गन्धं कल्पयामि स्वाहा हरिद्रा कुङ्कुमं कल्पयामि स्वाहा मङ्गलाक्षतां कल्पयामि स्वाहा पुष्पमालां कल्पयामि नमः स्वाहा
पुष्पैः पूजयामि नमः स्वाहा आदिलक्ष्मी नमः धान्यलक्ष्मी नमः धैर्यलक्ष्मी नमः संतानलक्ष्मी नमः गजलक्ष्मी नमः विद्यालक्ष्मी नमः वीरलक्ष्मी नमः अष्टैश्वर्य महालक्ष्मी नमः कमलात्मिका देवी नमो नमः नानाविधपरिमलपत्रपुष्पाणि समर्पयामि धूपं कल्पयामि नमः स्वाहा धूपदीपानन्तरमाचमनीयं कल्पयामि नमः स्वाहा नैवेद्यस्थाने प्रोक्षपरिशिष्य भूर्भुवः स्वाहा कमलात्मिका देवी नमः आचमनीय हर्पयामि समस्तोपचारान् समर्पयामि होम निर्विघ्नता सिद्ध्यर्थं गणपति मंत्रेण आहुतिं होनेत् ओम गणानाहं त्वा गणपतिं हवामहे ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोदविश्वेद सादरं स्वाहा तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि नमो वराधपतये नमो गणपतये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्नविनाशिने सुभसदाय श्रीवरदमूर्तये नमो नमः स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा महागणपतये तन्नमः महागणपति प्रसादेन अभिगणमस्तु अदे श्री कमलात्मिका देवी होमं होष्ये ओम हिरण्यवर्णां हरिणीं सुवर्णरजतश्वजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावह तां महावह जातवेदो लक्ष्मीमनपगामिनीं हिरण्यं वृन्दे जङ्गामस्वं पुरुषानहम् अश्वपूर्वामृतमध्यां स्थिनाथप्रबोधिनीं श्रीगन्धेवीं वक्ष्मजे श्रीर्मा देवीर्जुषतां गां सोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहो वक्ष्मजे श्रियं चन्द्रां प्रभासां ससाज्वलन्तीं श्रीकल्लोके देवजुष्टामुधारां तां पद्मिनीं चरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसा नुदन्तभाजान्धराजास्तबाह्या लक्ष्मीः उपैदुमां देवसखकीर्तिश्च मणिना सह प्रादुर्बोधोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुद्विभासामलां ज्येष्ठामलक्ष्मीर्नाशजाम्यहम् अबोधिमसमृत्तिं च सर्वान्नर्णतमे गृहात् गन्धद्वारान्दुरादर्शां नित्यपुष्टाङ्गरीषणीं तामिहो वक्वजे सृजं मनसः काममागोदिं वाचः सत्यमसीमहे पशूनां रूपवन्नस्य मजिश्रेयशगतां सह कर्तमेन प्रजाभूतामहि सम्भवकर्तमाशिकं वासिकमे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि शिक्लीतवसमे गृहेण स देवीं मातरं शिखं वासिकमे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावह आर्द्रां यक्करिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावह तां महावह जातवेदो लक्ष्मीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वाहन्वन्देजं पुरुषानहं स्वाहा महादेव्यै च विद्महे विष्णुपत्नी च धीमहि ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः
जगत्प्रसोद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसोद्यै ऐं नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसोद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसोद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसोद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसोद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा
ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः हे नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा
ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा ॐ श्रीं ह्रीं क्लीं ऐं सौः ॐ श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा श्री कमलात्मिका देव्याय तन्नः मम महादेव्यै च विद्महे विष्णुपत्नी च धीमहि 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 ॐ कमलात्मिका देव्याय तन्नः मम सुमनसवन्दितसुन्दरि माधवी चन्द्र सहोदरि हे मम जे
मुनिगणवन्दितमोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते पङ्कजवासिनि देवसुपूजित सद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदनकामिनि आदिलक्ष्मी सदा पालय माम् आदिलक्ष्मी सदा पालय माम् ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा मयि कुरु मङ्बुजमङ्गलवासिनि मङ्गलदायिनि मञ्जुगते मदिमलहारिणि मञ्जुलभाषिनि मन्मदधात विनोदरते मुनिजनपालिनि मौक्तिकमालिनि सद्गुणवर्षिणि सातुनुते जय जय हे मधुसूदन मोहिनि मोदविदायिनि वेदनुते जय जय हे मधुसूदन मोहिनि मोदविदायिनि वेदनुते ओम श्रीं ह्रीं क्लीं जगत्प्रसूद्यै नमः स्वाहा कलिमलहारिणि कामितधायिनि कान्तिविदायिनि कान्तहिते कमलदलोपमकम्रपदद्वयसिञ्चिरनूपुरनाथयुते कमलसुमालिनि काञ्चनहारिणि लोकसुखैषिणि साविनुते जय जय हे मधुसूदन मोहिनि मोदविदायिनि वेदनुते जय जय हे मधुसूदन मोहिनि मोदविदायिनि वेदनुते ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा कुवलजमेचकनेत्रकृपा परिपालित संसृतभक्तकुले गुरुवरशङ्कर सन्नुतितुष्टिसुवृष्टसुहेमसमामलके रविकुलवारिधि चन्द्रसमादरमन्त्रगृहीतसुपाणितले जय जय हे मधुसूदन मोहिनि मोदविदायिनि वेदनुते जय जय हे मधुसूदन मोहिनि मोदविदायिनि वेदनुते ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः स्वाहा कमलात्मिका देव्याय तन्नमः ओम नमो नारायणाय स्वाहा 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 नारायण सहिता जय कमलात्मिका देव्याय तन्नमः कमलात्मिका देवी परिपूर्ण प्रसादेन भक्तजनानां सकलविध विघ्न दृष्टि शत्रु क्षुत्र मृत्यु संकट व्याधि उपद्रवाणां निवारण प्रसिद्ध्यर्थं समस्त मंगल अवाप्त्यर्थम सकलविध सुख सौभाग्य क्षेमलाभ स्थिरधर लक्ष्मी कटाक्ष प्राप्ति सिद्धिरस्तु अतः प्रार्थना होम होष्ये त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् ओम जुंसाहा नक्षत्रे मेषरासु जातं लोकेश नामधेयं सर्वनक्षत्रे कुंभरासु जातं सुजन्नामधेयम् अस्य यजमानस्य सहकुटुम्बस्य अनुकूलं प्रयच्छ प्रतिकूलं नाशय नाशय आपतो नाशय नाशय संपदो वर्धय वर्धजा सर्वाभीष्टसिद्धिं कुरु गुरु दीर्घायुष्मन्तं कुरु गुरु आयुष्मतीं कुरु गुरु सकजुम्बों गुरु भार्गवं व्यबन्धनान् मृत्योर्मुक्षीयमामृतात् स्वाहा त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् ॐ जुं स्वाहा जन्मनक्षत्रे जन्मरासौ जातं नामनक्षत्रे नामरासौ जातं सहस्रार डिवैन् रिचुअल्स् नाम्नालङ्कृतम् अस्य यज्ञशालायां सर्वेषां यजमानकर्तॄणाम् आचार्यकर्तॄणां सर्वेषां च अनुकूलं प्रयच्छ प्रतिकूलं विनाशय विनाशय मृत्योर्पालय पालय आपतो नाशय नाशय संपदो वर्धय वर्धजा अष्टैश्वर्यात् बुद्धिसमृद्धिं कुरु गुरु सर्वत्र क्रियानुकूलशेखरं कुरु गुरु सकलक्षेमाभिवृद्धिं कुरु गुरु सकलजनाकर्षणप्राप्तिं कुरु गुरु दैवसान्निध्य अभिवृद्धिप्राप्तिं कुरु गुरु सहजुम् ओम् उर्वारुकं बन्धनान् मामृतात् स्वाहा गौरी माके सलिलानि दक्षद्येकपदे द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूषे सहस्राक्षरा व्योमन् स्वाहा गौरी समेत अमृतमृत्युञ्जयाय तन्नमः अदे पुनः अर्घ्यापनासं प्रोक्ष्य
ओम हिरण्यवर्णां हरिणीं सुवर्णरजतश्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेतो महावः। ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः। अस्मिन् अग्नौ श्री कमलात्मिका देवीं पुनर्ध्यायामि आवाहयामि। नमः। आसनं कल्पयामि नमः स्वाहा। पाद्यं कल्पयामि स्वाहा। अर्घ्यं कल्पयामि स्वाहा। आचमनीयं कल्पयामि नमः स्वाहा। स्नानं कल्पयामि नमः स्वाहा। स्नानानन्तरम् आचमनीयं कल्पयामि नमः स्वाहा। This is the Purnavadi. This is the final offerings for today's ritual. Please touch this and pray your wishes. आचमनीयं कल्पयामि नमः स्वाहा। ओम युवासुवासाः परिवेदागाः ते सपुस्रेजाहं भवति जायमानः तन्धीराशकवचमुह्नयन्ति स्वाधियो मनसा देवयन्ताः। ॐ वासो ददाति सर्वा एव देवताः प्रीणाति। ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः। कमलात्मिका देवी नमः। सकञ्चिकवस्त्रं समर्पयामि नमः स्वाहा। ओम सुमङ्गलेर्जम्बतोर्मागं समेत पश्यताम् इमां सु इन्द्रमेटुः सुपुत्र सुभगाहं कुरु पुत्रानाथे किपतिमेकादशं घृति। श्री ओम श्रीं ह्रीं क्लीं ऐं सौः जगत्प्रसूद्यै नमः। माङ्गल्यसूत्रं समर्पयामि नमः स्वाहा। ओम प्राधरग्निं प्राधरेन्द्रहं हवामहे प्राधरमित्रावरुणा प्राधरश्विनाः प्रादर्भकं भूषणं ब्रह्मणस्पतिं प्रातः सोममुतरुद्रहं भुवेमां भगमुग्रहं भुवेम भजं पुत्रमतिथेर्जो विधर्ता आध्रसिद्ध्यं मण्डमानस्तुरश्चिथे राजादित्यं वहं भक्षीत्याह वह प्रणेदर्भगसत्यरातो भगे मां धिजमुतवदन्नः वह प्रणोजन जगोभिरस्वैर्वह नृपन्तस्याम उदेधानीं भगवन्तस्यामोध प्रवित्व उदमध्ये उदोधितामघवन् सूर्यस्य भगयेव भगवाहुम् अस्तु देवाः देन भजं भगवन्तस्याम तन्त्वावह सर्व इज्जो हवीमि समध्वराजोषसो नमन्थाम् अर्वासीरं वसुपितं भकन्नः अस्वावधीर्घोमधीर्णवुषासः कृतं गहाना विश्वतः प्रभीनाः योमाग्ने भागिनकुं सन्तमता भागं चिकीर्षति भाग्यदेवतायै नमः। ॐ पूर्णाहुतिमुत्तमाञ्जहोदे सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अस्यामेव प्रतिष्ठति देवदेवोत्तमादि देवता सार्वभौमादि अखिलाण्डकोटि ब्रह्माण्डराजिकायै भक्तानां सकल सुख सौभाग्य प्रदायिनी भक्तानां अष्टलक्ष्मी प्राप्तिकारिणी सकल दायित्व दुख निवारिणी सदा संतोष अनुग्रह प्रदायिनी श्री आदि महालक्ष्मी स्वरूपिणी कमलात्मिका देवी नमो नमः। ये ते गन्धाक्षर कुंभोबलताम्बूल रचितार महापूर्णाहुतिं समर्पयामि नमः स्वाहा।
पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते इतः पूर्वं प्राणबुद्धिदेहधर्माधिकारतः जाग्रत्स्वप्नसुषुप्त्यवस्थासु मनसा वाचा कर्मणा हस्ताभ्यामत्यादरेण शिष्टा यस्पृतं यदुक्तं यद्घृतं तत्सर्वं ब्रह्मार्पणं भवतु स्वाहा औषधपरब्रह्मणे तन्नववा सप्तदे अग्ने समितः सप्तजिह्वा सप्तहृदयः सप्तधाम प्रियाणि सप्तहोत्रा सप्तयोनिराभरणस्वघृतेन अग्नजे सप्तवदै तन्नवमा ह्रीश्च ते लक्ष्मीस्य पत्न्यो ओहोरात्रे पार्श्वे अमुं मणिषाणा सर्वं मणिषाणां प्रायस् गुह्यादि गुह्यगोप्त्रीत्वं ग्रहाण अर्घ्यं धत्वा अग्नजैर्महामन्त्रहीनं क्रियाहीनं भक्तिहीनं हुतासना यत् हुतं तमया देवा परिपूर्णं तस्तुते प्रायश्चित्तानि शेषं तपःकर्मात्मकानि वै यानि तेषामशेषाणां कृष्णाजिर्मः कृष्ण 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 कृष्णाभिवादये समकाले धूपदीपनैवेद्यादिनाराध्य स्वाहा दशाङ्कं कुङ्कुलं धूपं सुगन्धं च सुमनोहरम् आग्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् कमलात्मिकादेवी जै नमो नमः धूपमाग्रापयामि साध्यं त्रिवर्तिसंयुक्तं वर्णेन योजितं वजाग्रहाणमङ्गलं दीपं कमलात्मिकादेवी जै नमः ज्ञानप्रदोषदीपं दर्शयामि अनन्तरमाचमनीयं समर्पयामि नैवेद्यं प्रोक्षपरिशिष्य भूर्भुवस्सुवः भक्ष्यभोज्यसमायुक्तं नैवेद्यं प्रतिगृह्यताम् कमलात्मिकादेवी जै नमो नमः आवाहिताभ्य सर्वाभ्यो देवताभ्यो नमः क्षीरपायसं निवेदयामि अनन्तरमाचमनीयं समर्पयामि भूर्भुवस्सुवः बलेन बलितं सर्वं त्रैलोक्यं च चराचरं बलस्यास्य प्रदानेन आवाहिताभ्य सर्वाभ्यो देवताभ्यो नमः नारिकेलगण्डध्वज कदलीफल दाडिमीफलं निवेदयामि अनन्तरमाचमनिहर्पयामि भूर्भुवस्सुवः कोकीफलसमायुक्तं नागवल्लीतलैर्युधं कर्पूरचूर्णसंयुक्तं कर्पूरताम्बूलं निवेदयामि समस्तोपचारान् समर्पयामि अथ कर्पूरज्योतिः ॐ बहुह्वै बह्वस्वाजै बह्वजाधिकाजै बहुव्रीह्यवाजै बहुमाघजलाजै बहुहिरण्याजै बहुहस्तिकाजै बहुदाघपूरुषाजै रजमध्ये पुष्टिमध्ये बहुराजस्पोषाजै राजास्तु सर्वस्याब्जै सर्वस्यैब्जै सर्वमेव तेनाप्नोति सपरिवार कमलात्मिकादेवी नमो नमः कर्पूरनीराजनं सन्दर्शयामि दिव्यरक्षां धारयामि ॐ हर Please take the Panchamuga Karpura Arati.
योपां पुष्पं वेद पुष्पवान् प्रजावान् वृषवान् भवति चन्द्रमा वाभां पुष्पमोह पुष्पवान् प्रजावान् वृषवान् भवति एवं वेता योपामायतनं वेता आयतनवान् भवति मन्त्रपुष्पाञ्जलिं समर्पयामि यज्ञेन यज्ञमयजन्त देवाः धर्माणि धर्माणि प्रसमान्यासन् देहानाकं महिमानस्य जन्ते प्रपूर्वे साध्याः सन्ति देवाः तत्त्वायामि ब्रह्मणा वन्दमानसदासाः स्तेजमानो हविर्भिः अस्मात् कुम्भातारादितकमलात्मिका देवीं यदा सुखमिदास्तानमुदिष्टा भजामि ॐ देवस्य त्वासविदुप्रसवे अश्विनोर्बाहुभ्याः हस्ताभ्याम् अश्विनोर्वैषज्येनां ब्रह्मवर्चसा याभिषिञ्चामि ॐ देवस्य त्वासविदुप्रसवे अश्विनोर्बाहुभ्याः पूष्णो हस्ताभ्याम् ॐ लवन्देह पुत्रान् लवन्देह पौत्रान् सर्वस्याब्ध्यै सर्वस्य जिद्यै सर्वमेव तेनाप्नोति सर्वं जगति हृद्यास्महं येर्णवसोपसद्याम् अनुराधान् हविषा वर्धयन्तः सतं जीवं वरदः वीराः श्रीर्वर्चस्वमायुष्यमारोहग्यमावीताम् धान्यं धनं वसुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायोः दीर्घायुष्यमस्तु कमलात्मिका देवी प्रसादपरसिद्धिरस्तु Please take the today's Homam Prasada, Kamala Devi Homam Prasada. Please take the Prasada. Please take the Homa Raksha. So we successfully completed the Sharda Purnima special Kamalatmika Devi Homam. We specially thanks our registered devotees who participated in this event and made more auspicious. Thanks for choosing us. Thanks for watching. Thanks for your participation.